नमस्ते प्रिय प्रेक्षकः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी सिन्धुनदीजलसन्धिनिरासात् परं पाकिस्तानराष्ट्रं भारतं निरन्तरं तर्जयति। यदि सिन्धुजलनिरोधनं करोति चेत् अण्वायुधयुद्धं भविष्यति इत्येव तेषां भीषा। उरी जलबन्धस्य विमोचनं कृत्वा भारतराष्ट्रेण प्रथमप्रहरं कृतम्। अतः एव पाकिस्तानराष्ट्रे जलं नद्यां जलोपप्लवः सञ्जातः। ग्रामीणान् सुरक्षार्थं नदीतीरात् बहुदूरेषु अवासयन् च। इत्थं पाकिस्तानराष्ट्रस्य सुशक्तं प्रतिरोधं भारतसर्वकारः करिष्यति। भारतीयशून्याकाशपर्यवेक्षकसङ्घस्य ISRO पूर्व अध्यक्षचरः श्री कस्तूरिरङ्गन् महोदयः दिवं प्राप्तः। सः 84 वर्षीयः आसीत्। राज्यसभासदस्यः, आसूत्रण आयोगः इत्यादिषु अस्य योगदानम् आसीत्। भारतसर्वकारः पद्मभूषणेन महात्मानं येनम् अनुमोदयत् च। धन्यवादः।